धर्मक्षेत्रे कुरुक्षेत्रे समावेतायोच्चव महाकापाण्डवच्चैव किमकुरत्कथसन्धय दृष्ट्वा तु पाण्डवानीकं द्रविडं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पच्छेत्थं पाण्डुपुत्रमाचार्य महातिञ्चमं द्रविडं दुग्धपुत्रेण तव शिष्येन दिमाता अत्र शूरमहेश्वास भीम अर्जुनसमायुधि युधान विराटश्च द्रुपदश्च महारथः दुष्टकेतुश्च कीर्तनः काशीराजश्च वीर्यवान् पुरोजित् कुन्तीभोजश्च शैवश्च नरपुङ्गवः अभिमन्युश्च विक्रान्ता उत्तमौजश्च वीर्यवान् सौभद्रो द्रौपदेयश्च सर्व एव महारथाः अस्माकं तु इष्टये तानि बोधविचन्दम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवन् भीष्मश्च कर्णश्च कृपश्च समितिञ्जये अश्वत्थामयुधानश्च सौमदत्तिस्तथैव च अन्ये च भवाशूरा मदत्ते तक्तजीविता नानाशास्त्रप्रहारణ सर्वयुद्धविशारदा अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तिदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यदा भागामवस्थितः भीष्ममेवाभिरक्षस्तु भवन्तः सर्व एव हि तस्य सञ्जयमहर्षां कुरु वृद्धपितामहः सिंहनादविनोदश्च शङ्खं दद्मो प्रतापवान् तदशङ्कश्च भैरश्च परवानुकगोमुख सहसैवाभ्यहन्यश्च शब्दमुलोऽभवत् तदश्वेतैः युक्ते महती चन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खप्रतापौ पाञ्चजन्यं ऋषिकेशो देवदत्तं तेनाजय काम्नं दद्महाशङ्खं भीमकर्मवृकोदर अनन्तविचरं राजा कुन्तीपुत्र युधिष्ठिर नकुलसहदेवश्च सवोषामणिपुष्पकौ काशश्च परमेश्वास शिखण्डीश्च महारथः दुष्टविराटश्च सात्यकृष्टपराजिता द्रुपदो द्रौपदेयश्च सर्वश्च पृथ्वीपते सौभद्राश्च महाबाहु शङ्खदद्मो पृथक् पृथक् सघोषदाष्टराष्ट्राणां हृदयानेव धारयात् नवश्च पृथिवीच्चैव तुमलो व्यानुनादयान् अतवेस्तु दुष्टराष्ट्राणां कपिध्वज प्रवृत्ते शास्त्रसमाप्ते धनुरुद्यम पाण्डवा।